पञ्चचत्वारिंशः सर्गः। वानरबलप्रतिष्ठा। सर्वांश्चाहूय सुग्रीवः प्लवगान् प्लवगर्षभः पुनस्तानब्रवीद्भूयो रामकार्यार्थसिद्धये एवमेतद्विजेतव्यं यन्मया परिकीर्तितं तदुग्रशासनं भर्तुः विज्ञाय हरिपुङ्गवाः शलभा इव सञ्छाद्य मेदिनीं सम्प्रतस्थिरे रामः प्रस्रवणे तस्मिन्न्यवसत् सह लक्ष्मणः प्रतीक्षमाणस्तम्मा संयः सीताधिगमेकतः उत्तरान्तो दिशां रम्यां गिरिराजा समावृतं प्रतस्थे हरिभिर्वीरो हरिः शतवलिस्तदा पूर्वान् दिशं प्रति ययौ विनतो हरियूथपः ताराङ्गदादिसहितः प्लवगः पवनात्मजः अगस्त्यचरितामाशां दक्षिणां हरियूथपः पश्चिमान्तो दिशं घोरां सुषेणः प्लवगेश्वरः प्रतस्थे हरिशार्दूलो भृशं मरुणपालितां ततः सर्वादिशो राजा चोदयित्वा यथा तथं कपिसेनापतीन्मुख्यान् मुमोद सुखितः सुखम् एं सञ्चोदिताः सर्वे राजा वानरयूथपाः स्वां स्वां दिशमभिप्रेत्य त्वरिताः सम्प्रतस्थिरे आनेष्यामहे सीतां हनिष्यमश्च रावणं नन्दतश्चोन्नदन्तश्च गर्जन्तश्च प्लवङ्गमाः क्वेलन्तो धावमानाश्च विनदन्तो महाबलाः अहमेको हनिष्यामि प्राप्तं रावणमाहवे ततश्चोन्मथ्य सहसा हरिष्ये जनकात्मजां वेपमानां श्रमेणाद्य भवद्भिः स्फीयतामिति एक एव हरिष्यामि पातालादपि जानकीम् एवमतिष्याम्यहं वृक्षान् पातयिष्याम्यहं गिरीन् धरणीं धारयिष्यामि क्षोभयिष्यामि सागरान् अहं योजनसङ्ख्यायाः प्लविता नात्र संशयः शतं योजनसङ्ख्यायाः शतं समधिकं ह्यहं भूतले सागरे वापि शैलेषु च वनेषु च पातालस्यापि वा मध्ये न ममाच्छिद्यते गतिः इत्येकैतं तदा तत्र वानराबलदर्पिता ऊचुश्च वचनं तत्र हरिराजस्य सन्निधौ इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे हनुमत्सन्देशो नाम पञ्चचत्वारिंशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।